धनुरुद्यम्य पांडवः
ऋषिकेशं तदा वाक्यं इदं आहो महीपते अर्जुन उवाच छेनयोर्भयोर्मध्ये रथं स्थापय मेऽच्युत यावदेतान् निरीक्ष्येऽहं युद्ध कामान् उपस्थितान् वयर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे यत्समानानवेक्ष्येऽहं ये तत्र समागतः धार्तराष्ट्र सदुर्बुद्धे युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेश गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोण प्रमुखता सर्वे सञ्चामहीक्षितां उवाच पार्थ पश्यतान् समवेतान् कुरु नीति तत्र पश्यसितान् पार्थ पितृनाथ पिता महान् आचार्यान् मातुलान् भातृन् पुत्रान् पौत्रान् सखीं तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्व शकुन्तेय सर्वान् दुबन्धुमवस्थितान् कृपया परया विष्ट विषिदन्निदमब्रवीत् अर्जुन उवाच दृष्टे मम सजनं कृष्ण युजुत्सुंसामुपस्थितं छिदन्ति मम गात्राणि मुखं च परिशोषते बेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसते हस्तात् तक्षैव परिदह्यते न च संयम्यवस्थातुं भ्रमतीव च मे मनः आनन्दमूर्तिं तमहं नमामि।
Thank you.
Thank you.
अभयानंता करुणा धारा।